मे चामुण्डे मुण्डमालासृक् चर्चिते विघ्ननाशिनी कृपया हर मे विघ्नं मन्त्रसिद्धिं प्रयच्छ मे महालक्ष्मी महोत्साहे क्षोभसन्तापनाशिनी कृपया हर मे विघ्नं मन्त्रसिद्धिं प्रयच्छ मे मिनिमातृमये देवी मिनिमात्रे बहिष्कृते एके बहुविधे देवी विश्वरूपे नमोऽस्तुते एतत् स्तोत्रं पठेद् यस्तु कर्मारम्भेषु संयतः विदर्भां वा समालोक्य तस्य विघ्नं न जायते कुलीनस्य द्वारदेवाः कथितास्तव पुत्रक दीक्षाकाले नित्यपूजा समयेनार्चयेद्यदि तस्य पूजाफलं वत्स नीयते यक्षराक्षसैः यदि व्रीडापरा साधु भोजने तद्गृहाद् बहिः स्थितः पठेत् स्मरेत् स्तोत्रम् यावत् तृप्तिः प्रजायते आचम्य मुखवासादि ताम्बूलं च निवेदयेत् ततो दद्यात् पुनर्मल्यं गन्धं चन्दनपङ्किलं विसृज्य प्रदक्षिणीकृत्य वरं प्रार्थ्य सुखी भवेत् अन्या यदि न गच्छेतु निजकन्यां निजानुजाम् अग्रजामातुलानीं वा मातरं तत्सपत्निकाम् पूर्वाभावे परा पूज्या मन्दशायोषितो मतः सर्वाभावे ह्येकतरा पूजनीया प्रयत्नतः एकश्चित् कुलशास्त्रज्ञः पूजार्हस्तत्र भैरव सर्व एव सुराः पूज्याः सत्यं ब्रह्म शिवादयः एकाचिद्युवती तत्र पूजिता चावलोकिता सर्वा एव परादेव्यः पूजिताः कुलभैरव कुण्डलिनीस्तवः जन्मोद्धारनिरीक्षणीह तरुणी वेदादिबीजादिमा नित्यं चेतसि भाव्यते भुवि कदा सद्वाक्यसञ्चारिणी मां पातु प्रियदासविपदं संहारयित्रीधरे धात्रीत्वं स्वयमादिदेव वनितादीनातिदीनं पशुम् रक्ताभामृतचन्द्रिकालिपिमयी सर्पाकृतिर्निद्रिता जाग्रत्कुर्म समाश्रिता भगवती त्वं मां समालोकय मांसोत्गन्धकुगन्धदोषजडितं वेदादिकार्यान्वितं स्वल्पान्यामलचन्द्रकोटिकिरणैर्नित्यं शरीरं कुरु सिद्धार्थी निजदोषवित्सलगतिर्व्याजीयते विद्यया कुण्डल्या कुलमार्गमुक्तनगरी माया कुमार्गश्रिया यद्येवं भजति प्रभातसमये मध्याह्नकालेऽथवा नित्यं यः कुलकुण्डली जयपदां भोजं स सिद्धो भवेत् बाह्वाकाशचतुर्दलेति विमले वाञ्छाफलोन्मूलके नित्यं सम्प्रति नित्यदेहघटिता सङ्केतिता भाविता विद्याकुण्डलमानिनि स्वजननी मायाक्रिया भाव्यते यस्तैः सिद्धकुलोद्भवैः प्रणतिभिः सत्स्तोत्रकैः सम्भुभिः वेदः सङ्करमोहिनि त्रिभुवनच्छाया पटोद्गामिनी संसारादिमहासुखप्रहरणी तत्र स्थिता योगिनी
सर्वग्रन्थिविभेदिनि स्वभुजगा सूक्ष्मातिसूक्ष्मा परा ब्रह्मज्ञानविनोदिनी कुलकुटिव्याघातिनी भाव्यते वन्दे श्रीकुलकुण्डलीं त्रिबलिभिः साङ्गैः स्वयम्भुप्रियम् प्राविष्ट्याम्बरमारचित्तजबलां बालाबलां निष्कलां या देवी परिभाति वेदवदना सम्भावनीतापिनी स्वेष्टानां शिरसि स्वयम्भुवनिदातां भावयामि क्रियां वाणी कोटिमृदङ्गनादमदना निःश्रेणिकोटिध्वनिः प्राणेशी रसराशिमूलकमलोल्लासैकपूर्णानना आषाढोद्भवमेघवाजनयुतध्वान्ताननास्थायिनी माता सा परिभातु सूक्ष्मपथगा मां योगिनां शङ्करी त्वामाश्रित्य नरा व्रजन्ति सहसा वैकुण्ठकैलासयो रानन्दैकविलासिनी शशिशतानन्दाननां कारणं मातः श्रीकुलकुण्डलिप्रियकरे काली कुलोद्दीपने तत्स्थानं प्रणमामि भद्रवनिते मामुद्धरं त्वं वसुम् कुण्डली शक्तिमार्गस्थं स्तोत्राष्टकमहाफलम् यः पठेत् प्रातरुत्थाय स वै योगी भवेत् ध्रुवम् कुण्डलिनी स्तवः ॐ कुण्डलिनी स्तोत्रम् कृत्यानाशक श्रीवगला सूक्तम् यान्ते चक्रुरामे पात्रे याञ्चक्रुर्मिश्रधान्यके आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यान्ते चक्रुः कृकबाका वजेबायां गुरीरिणी अभ्यां ते कृत्यायां चक्रुः पुनः प्रतिहरामि ताम् यान्ते चक्रुरेकसभे पशूनामुभयादते गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यान्ते चक्रुरमूलायां बलगं वा नराच्यां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गाभिपत्ये पूर्वाघ्नाभूतदुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यान्ते चक्रुः सभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यान्ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यान्ते कृत्यां कूपे बदधुः श्मशाने वा निचक्रुः शद्यनि कृत्यां यां चक्रुः पुनः प्रतिहरामि ताम् यान्ते चक्रुः पुरुषस्यास्थे अग्नौ शङ्कसुके च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अपथैनाजभारेणां तां पथेदः प्रहिण्मसि अधीरो मर्याधीरेभ्यः सञ्जभाराचित्या यश्चकार न सशाक कर्तुं सस्रे पादमङ्गुरिं चकार भद्रस्मभ्यम् असगो भगवद्भ्यः कृत्या कृतं बलगिनं मूलिनं सपथिप्ययम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विध्यत्वस्तया बगलामुखी कवचम् श्रीभैरवी उवाच श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशन श्रीभैरव उवाच कवचं शृणु वक्ष्यामि
भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत् शिरो मे बगला पातु हृदयमेकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वाधरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्परतरा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्या समयं पातु मातङ्गी पूरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा रन्ध्रे हि बगला दिव्याः कवचं मन्मुखोदितं न वैदेयममुख्याय सर्वसिद्धिप्रदायकम् पठनाद्धारणादस्य पूजनाद् वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वस्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद् वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती श्रीबगलामुखी कवचम् ॐ श्रीबगलामुखी शत्रुविनाशककवचम् श्रीगणेशाय नमः श्रीपीताम्बरायै नमः श्रीदेव्योवाच नमस्ते शम्भवे तुभ्यं नमस्ते शशिशेखर त्वत्प्रसादाच्च तं सर्वम् अधुना कवचं वद श्रीशिव उवाच शृणु देवि प्रवक्ष्यामि कवचं वरमाद्भुतं यस्य स्मरणमात्रेण रिपोस्तम्भो भवेत्क्षणात् कवचस्य च देवेशि महामाया प्रभावदः पङ्क्तिश्छन्दः समुद्दिष्टं देवता बगलामुखी धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ओंकारो मे शिरः पातु ह्रीङ्कारो वदने वदु बगलामुखिदोर्युग्मं कण्ठे सर्वसदा वदु दुष्टानां पातु हृदयं वाचं मुखं ततः पदम् उदरे सर्वदा पातु स्तम्भयेदि सदा मम जिह्वां कीलय मे मातर् बगला सर्वदा वदु बुद्धिं विनाशय पादौ तु ह्रीं ॐ मे दिग्विदिक्षु च स्वाहा मे सर्वदा पातु सर्वत्र सर्वसन्धिषु इति ते कथितं देवि कवचं परमाद्भुतं यस्य स्मरणमात्रेण सर्वस्तम्भो भवेत्क्षणात् यद्धृत्वा विविधा दैत्या वासवेन हताः पुरा यस्य प्रसादात् सिद्धोऽहं हरिः सत्त्वगुणान्वितः वेधा सृष्टिं वितनुते
कामः सर्वजगज्जयी लिखित्वा धारयेत् यस्तु कण्ठे वा दक्षिणे भुजे खट्कर्म सिद्धिस्तस्यासु मम तुल्यो भवेद्ध्रुवम् अज्ञात्वा कवचं देवी तस्य मन्त्रो न सिद्ध्यति श्रीबगलामुखी शत्रुविनाशकं कवचम् ॐ ब्रह्मास्त्रबगलाकवचम् श्रीब्रह्मोवाच विश्वेशं दक्षिणामूर्ते निगमागमवित्प्रभो मह्यं पुरा त्वया दत्ता विद्या ब्रह्मास्त्रसंहिता तस्य मे कवचं ब्रूहि येनाहं सिद्धिमाप्नुयाम् भवामि वज्रकवचं ब्रह्मास्त्रन्याशमात्रदः श्रीदक्षिणामूर्तिरुवाच शृणु ब्रह्मन् परं गुह्यं ब्रह्मास्त्रकवचं शुभं यस्योच्चारणमात्रेण भवेद्वै सूर्यसन्निभः सुदर्शनं मया दत्तं कृपया विष्णवे तथा तद्वत् ब्रह्मास्त्रविद्यायाः कवचं कथयाम्यहम् अष्टाविंशत्यस्त्रहेतुम् आद्यं ब्रह्मास्त्रमुत्तमम् सर्वतेजोमयं सर्व सामर्थ्यविग्रहं परं सर्वशत्रुक्षयकरं सर्वदारिद्र्यनाशनं सर्वावच्छैलरासेन मस्त्रकं कुलिशोपमं न तस्य शत्रवश्चापि भयं शौर्यभयं जरा नरा नार्यश्च राजेन्द्र खगाव्याघ्रादयोऽपि च तं दृष्ट्वा वशमायान्ति किमन्यत् साधवो जनाः यस्य देहे न्यसिद्धीमान् कवचं बगलामयं स एव पुरुषो लोके केवलः सङ्गरूपमः न देयं परिशिष्याय सठाय पिशुनाय च दातव्यं भक्तियुक्ताय गुरुदासाय धीमते कवचस्य ऋषिः श्रीमान् दक्षिणामूर्तिरेव च अस्यानुष्टुप्छन्दस्यात् श्री वगला चास्य देवता बीजं श्रीवह्निजाया च शक्तिः श्रीवगलामुखी कीलकं विनियोगश्च स्वकार्ये सर्वसाधके ध्यानम् शुद्धस्वर्णनिभां रामां पीतेन्दुखण्डशेखरां पीतगन्धानुलिप्ताङ्गीं पीतरत्नविभूषणां पीतोन्नतकुजां स्निग्धां पीतालाङ्गीं सुपेशलां त्रिलोचनां चतुर्हस्तां गम्भीरां मदविह्वलां वज्रादिरसनापाश मुद्गरं दधतीं करैः महाव्याघ्रासनां देवीं सर्वदेव नमस्कृतां प्रसन्नां सुस्मितां क्लिन्नां सुपीतां प्रमदोत्तमां सुभक्तदुःखहरणे दयार्द्रादीनवत्सलाम् एवं ध्यात्वा परेशानि वगलाकवचं स्मरेत् रक्षाकवचं बगला मे शिरः पातु ललाटं ब्रह्म संस्तुता बगला मे भ्रुवौ नित्यं कर्णयोः क्लेशहारिणी त्रिनेत्रा चक्षुषी पातु स्तम्भिनी गण्डयोस्तथा मोहिनी नासिकां पातु श्रीदेवी बगलामुखी ओष्ठयोर्दुर्धरा पातु सर्वदन्तेषु चञ्चला सिद्धान्नपूर्णा जिह्वायां जिह्वाग्रे शारदाम्बिके अकल्मषामुखे पातु चिबुके बगलामुखी धीरा मे कण्ठदेशे तु कण्ठाग्रे कालकर्षिणी शुद्धस्वर्णनिभा पातु
कण्ठमध्ये तथाम्बिका कण्ठमूले महाभोग स्कन्धौ शत्रुविनाशिनी भुजौ मे पातु सततं बगला सुस्मिता परा बगला मे सदा पातु कुर्परे कमलोद्भवा बगलाम्बा प्रकोष्ठौ तु मणिबन्धे महाबला बगला श्रीर्हस्तयोश्च कुरुकुल्लाकराङ्गुलीं नखेषु वज्रहस्ता च हृदये ब्रह्मवादिनी स्तनौ मे मन्दगमना कुक्षयोर्योगिनी तथा उदरं बगला माता नाभिं ब्रह्मास्त्रदेवता पुष्टिम् उद्गरहस्ता च पातु नो देववन्दिता पार्श्वयोर्हनुमद्वन्द्या पशुपाशविमोचिनी करौ रामप्रिया पातु उरुयुग्मं महेश्वरी भगमाला तु गुह्यं मे लिङ्गं कामेश्वरी तथा लिङ्गमूले महाक्लिन्ना वृषणौ पातु दूतिका बगला जानुनी पातु जानुयुग्मं च नित्यशः जङ्घे पातु जगद्धात्री गुल्फी रावणपूजिता चरणौ दुर्जया पातु पीताम्बा चरणाङ्गुलीः पादपृष्ठं पद्महस्ता पादाधश्चक्रधारिणी सर्वाङ्गं बगला देवी पातु श्रीबगलामुखी ब्राह्मी मे पूर्वतः पातु माहेशी वह्निभागतः कौमारी दक्षिणे पातु वैष्णवी स्वर्गमार्गतः ऊर्ध्वं पाशधरा पातु शत्रुजिह्वाधरा यधः रणे राजकुले वादे महायोगे महाभये बगला भैरवी पातु नित्यं क्लिङ्गाररूपिणी इत्येवं वज्रकवचं महाब्रह्मास्त्रसंज्ञकम् त्रिसन्ध्यं यः पठेद्धीमान् सर्वैश्वर्यमवाप्नुयात् न तस्य शत्रवः केऽपि सखायः सर्व एव च बलेनाकृष्य शत्रुं ख्यात् सोऽपि मित्रत्वमाप्नुयात् शत्रुत्वे मारुतातुल्यो धनेन धनदोपमः रूपेण कामतुल्यः स्यात् आयुषा शूलदृक्समः शनकादिसमो धैर्ये श्रिया विष्णुसमो भवेत् तत्तुल्यो विद्यया ब्रह्मन् यो जपेत् कवचं नरः नारी वापि प्रयत्नेन वाञ्छितार्थमवाप्नुयात् द्वितीया सूर्यवारेण यदा भवति पद्मभूः तस्यां जातं सतावृत्या शीघ्रं प्रत्यक्षमाप्नुयात् याता तुरीयं सन्ध्यायां भूषयायां प्रयत्नतः सर्वान् शत्रून् क्षयं कृत्वा विजयं प्राप्नुयान्नरः दारिद्र्यान्मुच्यते चाशु स्थिरा लक्ष्मीर्भवेद्गृहे सर्वान् कामान् अवाप्नोति सविशो निर्विशो भवेत् ऋणनिर्मोचनं स्याद्वै सहस्रावर्तनाद्विधे भूतप्रेतपिशाचादि पीडा तस्य न जायते द्युमणिर्भाजते यद्वत् स्याच्छी प्रभावतः स्थिरा भया भवेत्तस्य यस्मरेद्बगलामुखीं जयदम्बोधनं काम ममुखं देहि मे शिवे जपस्यान्ते स्मरति यो वै सोऽभीष्टफलमाप्नुयात् इदं कवचमज्ञात्वा यो जपेद्बगलामुखीं न स सिद्धिमवाप्नोति साक्षात् वै लोकपूजितः तस्मात् सर्वप्रयत्नेन कवचं ब्रह्मतेजसं नित्यं पदाम्बुजध्यानान् महेशानसमो भवेत् ब्रह्मास्त्रबगलामुखी कवचम् ॐ त्रैलोक्यविजयकवचम् श्रीभैरव उवाच शृणु देवि प्रवक्ष्यामि स्वरहस्यं च कामदम्
श्रुत्वा गोप्यं गुप्ततमं कुरु गुप्तं सुरेश्वरी कवचं बगलामुख्याः सकलेष्टप्रदं कलौ तत्सर्वस्वं परं गुह्यं गुप्तं च सरजन्मना त्रैलोक्यविजयं नाम कवचेशं मनोरमं मन्त्रगर्भं ब्रह्ममयं सर्वविद्याविनायकं रहस्यं परमं ज्ञेयं साक्षादमृतरूपकं ब्रह्मविद्यामयं वर्म दुर्लभं प्राणिनां कलौ पूर्णमेकोनपञ्चाशद् वर्णेरुक्तं महेश्वरी त्वद्भक्त्या वच्मि देवेशि गोपनीयं स्वयोनिवत् श्रीदेव्योवाच भगवन् करुणासार विश्वनाथ सुरेश्वर कर्मणा मनसा वाचा न वदामि कदाचन श्रीभैरव उवाच त्रैलोक्यविजयाख्यस्य कवचास्यास्य पार्वती मनुगर्भस्य गुप्तस्य ऋषिर्देवोऽस्य भैरवः उष्णिच्छन्दः समाख्यातं देवी श्रीबगलामुखी बीजं ह्रीं ॐ शक्तिः स्यात् स्वाहा कीलकमुच्यते विनियोगः समाख्यातः त्रिवर्गफलप्राप्तये देवि त्वं वटवर्मेतन् मन्त्रगर्भसुरेश्वरी विना ध्यानं कुतः सिद्धि सत्यमेतच्च पार्वती चन्द्रोषितमूर्धजां रिपुरशां मुण्डाक्षमालाकरां वालां सत्स्रकचञ्चलां मधुमदा रक्ताञ्जटाजूटिनीं शत्रुस्तम्भनकारिणीं शशिमुखीं पीताम्बरोद्भासिनीं प्रेतस्थां बगलामुखीं भगवती कारुण्यरूपां भजे ॐ ह्रीं मम शिरः पातु देवी श्रीबगलामुखी ॐ ऐं क्लीं पातु मे भालं देवी स्तम्भनकारिणी ॐ अं ईं हं भ्रुवौ पातु क्लेशहारिणी ॐ हं पातु मे नेत्रे नारसिंही शुभङ्करी ॐ ह्रीं श्रीं पातु मे गण्डौ अं आं ईं भुवनेश्वरी ॐ ऐं क्लीं संश्रुतौ पातु ईं ईं ऊं च परेश्वरी ॐ ह्लीं ह्लूं ह्लीं सदाभ्यान्मे नासां ह्लीं सरस्वती ॐ ह्रां ह्रीं मे मुखं पातु लां ऐं ऐं छिन्नमस्तिका ॐ श्रीं वं मे धरौ पातु ॐ ॐ दक्षिणकालिका ॐ क्लीं श्रीं शिरसः पातु कं खं गं घं च सारिका ॐ ह्रीं ह्रूं भैरवी पातु डम् अम् अः त्रिपुरेश्वरी ॐ ऐं सौं मे हनं पातु चं छं जं च मनोन्मनी ॐ श्रीं श्रीं मे गलं पातु झं यं टं ठं गणेश्वरी ॐ स्कन्धौ मे व्याड्डं ठं णं हुं हुं चैव तुतोदला ॐ ह्रीं श्रीं मे भुजौ पातु तं थं दम्बरवर्णिनी ऐं क्लीं सौस्तनौ पातु धं नं वं परमेश्वरी क्रौं क्रौं मे रक्षयति वक्षः फं वं भं भगदासिनी ॐ ह्रीं रां पातु कुक्षी मे मं यं रं बह्निवल्लभा ॐ श्रीं ह्रीं हुं पातु मे नाभिं शङ्खं घण्मुखपालिनी ॐ ऐं सौं पातु मे पृष्ठ शं हं हाटकरूपिणी ॐ क्लीं ऐं कटिं पातु पञ्चाशद्वर्णमालिका ॐ ऐं क्लीं पातु मे गुह्यम् अं आं कं गुह्यकेश्वरी ॐ श्रीं ॐ ह्रीं सदाभ्यान्मे ईं ईं खं खां स्वरूपिणी ॐ जुं सः पातु मे जङ्घे रूं रूं धम् अघहारिणी श्रीं ह्रीं पातु मे जानु ॐ ॐ णं गणवल्लभा ॐ ॐ श्रीं सः पातु मे गुल्फौ लीं लीं ॐ चं च चण्डिका श्रीं ह्रीं पातु मे वाणी ऐं ऐं छं छं जगत्प्रिया
ॐ श्रीं क्लीं पादु पादौ मे झं यं टं ठं भगोदर ॐ ह्रीं सर्ववपुः पातु अह त्रिपुरमालिनी ॐ ह्रीं पूर्वे शताभ्यान्मे झं झं डं ढं शिखामुखी ॐ सौः यां यां शताभ्यान्मे ईं ईं डं दं चतारिणा ॐ वारुण्यां च वाराहि ॐ थं दं धं च कम्बिला ॐ श्रीं मां पातु चौषन्यां पातु ॐ नं जनेश्वरी ॐ श्रीं मां चाग्नेयां ह्रीं भं मं धं च योगिनी ॐ ऐं मां पातु नैऋत्यां ह्रीं लं राजेश्वरी दधा ॐ श्रीं पातु वायव्यां ह्रीं लं वीतकेशिनी ॐ प्रभाते च मां पातु लीलं वागीश्वरी सदा ॐ मध्याह्ने च मां पातु ऐं क्षं शङ्करवल्लभा ॐ श्रीं ह्रीं क्लीं पातु सायं ऐं आं शाकम्भरी सदा ॐ ह्रीं निषादौ मां पातु ॐ सं सागरवासिनी क्लीं निशीथे च मां पातु ॐ सं हरिहरेश्वरी क्लीं ब्रह्मे मुहूर्तेभ्यात् लं लां त्रिपुरसुन्दरी विसर्गातु यत्स्थानं वर्जितं कवचेन तु क्लीं तन्मे सकलं पातु आं क्षं ह्लीं बगलामुखी इतीदं कवचं दिव्यं मन्त्राक्षरमयं परम् त्रैलोक्यविजयं नाम सर्ववर्णमयं स्मृतम् अप्रकाश्यं सदा देवी श्रोतव्यं च वाचिकं दुर्जनाय कुलीनाय दीक्षाहीनाय पार्वती न दातव्यं इत्याज्ञा पारमेश्वरी दीक्षाकायं विहीनाय शक्तिभक्तिविरोधिने कवचस्यास्य पठनात् साधको दीक्षितो भवेत् कवचेशमिदं गोप्यं सिद्धविद्यामयं वरं ब्रह्मविद्यामयं गोप्यं यथेष्टफलदं शिवे न कस्य कथितं चैतत् त्रैलोक्यविजयेश्वरम् अस्य स्मरणमात्रेण देवी सद्यो वशी भवेत् पठनाद्धारणादस्य कवचेशस्य साधकः कलौ विचरते वीरो यथा श्रीबगलामुखी इदं वर्म स्मरन् मन्त्रे सङ्ग्रामे प्रविशति यदा युत्सुः पठन् कवचं साधको विजयी भवेत् शत्रुं कालसमानं तु जित्वा स्वगृहमेति सः मूर्ध्नि धृत्वा यः कवचं मन्त्रगर्भसुसाधकः ब्रह्माद्यमरान् सर्वान् सहसा वशमानयेत् धृत्वा गले तु कवचं साधकस्य महेश्वरी वशमायान्ति सहसा रम्भाद्यप्सरसां गणाः उत्पातेषु घोरेषु भयेषु विविधेषु च रोगेषु च कवचेशं मन्त्रगर्भपठेन्नरः कर्मणा मनसा वाचा तदभयं शान्तिमिष्यति श्रीदेव्या बगलामुख्याः कवचेशं मयोदितं त्रैलोक्यविजयं नाम पुत्रपौत्रधनप्रदम् ऋणं च हरते सम्यक् लक्ष्मीर्भोगविवर्धिनी बन्ध्या जनयते कुक्षौ पुत्ररत्नं न चान्यथा मृत्वत्सा च बिभ्रियात् कवचं च गले सदा दीर्घायुर्व्याधिहीनश्च तत्पुत्रो वर्धते निशम् इतीदं बगलामुख्याः कवचेशं सुदुर्लभम् त्रैलोक्यविजयं नाम न देयं यस्य कस्यचित् अकुलीनाय मूर्खाय भक्तिहीनाय दम्भिने लोभयुक्ताय देवेशे न दातव्यं कदाचन लोभदम्भविहीनाय कवचेशं प्रदीयताम् अभक्तेभ्यो अपुत्रेभ्यो दत्त्वा कुष्ठी भवेन्नरः रवौ रात्रौ च सुस्नादः पूजागृहगतः सुधीः दीपमुज्ज्वाल्य मूलेन पठेद्वर्मेदमुत्तमम् प्राप्तौ सत्यां त्रिरात्रौ हि राजा तद्गृहमेष्यति मण्डेलेशो महेशानि
देवि सत्यं न संशयः इदं तु कवचेशं तु मया प्रोक्तं नगात्मजे गोप्यं गुह्यतरं देवि गोपनीयं स्वयोनिवत् इदं तु कवचेशं तु मया प्रोक्तं नगात्मजे गोप्यं गुह्यतरं देवि गोपनीयं स्वयोनिवत् बगलामुखी त्रैलोक्य विजयं कवचम् ॐ